శ్రీ గురవే నమ శ్రీ సీతారామాభ్యాన ముప్పై ఒకటవ సర్గ సీతాదేవికి వినపడనట్లు హనుమంతుడు రామకథను వర్ణించుట ఏం బహువిధాం చింతా చింతయుత్వా మహామతి సంస్రవే మధురం వాక్యం వైదేహ్యా వ్యాజారహ రాజా దశరథో నామ వాజిమాన్ पुण्यशीलो महाकीर्तिः इक्ष्वाकूनां महायसाः राजर्षीणां गुणश्रेष्ठः तपसा चर्षिभिस्समः चक्रवर्तिकुले जातः पुरं दरसमो भले अहिंसारतिरक्षुद्रो घृणीसत्यपराक्रमः मुक्यश्चेक्ष्वाकुवंशस्य लक्ष्मीवान्लक्ष्मीवर्धनः लक्ष्मीवर्धनः पृथु श्रीः पार्थिवर्षभः पृथिव्यां चतुरं ताय विसृतः सुखदः सुखी तस्य पुत्रः प्रियोज्येष्ठः ताराधिपनिभाननः रामो नाम विशेषज्ञः श्रेष्ठः रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता रक्षिता जीवलोकस्य धर्मस्य च परन्तपः तस्य तस्याभिसन्धस्य तस्या वृद्धस्य वचनात् पितुः सभार्य सहचभ्रात्रा वीरः प्रवाजितो वनं तने तत्र महोरन्ये मृगया परिधावता राक्षसानिहतस्सूरा बहवः कामरूपिणः जनार्दनवधं श्रुत्वा हतौ च करधूषणौ ततस्त्वमर्षापहृता जानकी रावणेन तु पञ्चयित्वा वने रामं मृगरूपेण मायया समार्गमानस्तां देवीं राम सीतामनिन्दिताम् आससादवनेमित्रं सुग्रीवं नाम वानरं ततः हत्वा रामः पुरपुरञ्जयः प्रायश्चत्कपिराज्यं तत् महाबलः सुग्रीवेनापि सन्दिष्टा हरयः कामरूपिणः दिक्षुः सर्वासुतां देवीं विचिन्त्व सहस्रशः अहं वचनात् शतयोजनमायतम् अस्या हेतोर्विशालाक्ष्याः सागरं वेगवान् प्लुतः यथा रूपं यथा वर्णं यथा लक्ष्मीं च निश्चिताम् अस्रौषं राघवस्याहं सेयमासाधितामय विररामौ वमुक्तासौ वाचं वा नरपुङ्गवः जानकी परं विस्मयमागता ततः सावक्रकेशान्ता सुकेशीकेशसंवृतं उन्नम्य वदनं भीरुः शिंसुपावृक्षमैक्षत निशंयसीता वचनं कपेश्च दिशश्च सर्वा प्रदिशश्च वीक्ष्य स्वयं प्रहर्षं परमं जगाम सर्वात्मना राममनुस्मरन्ती सातिर्यगूर्ध्वं च तथाप्यधस्तात् निरीक्षमाना तमचिन्त्यबुद्धिं ददर्शपिङ्गाधिपते रमान्त्यं वातात्मजं सूर्यमिवोधयस्तम् इत्यार्षे श्रीमद्